शं वरुणः शं नो भवद्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् शान्ति शान्ति शान्तिः पृथिवी शान्ता साग्निना शान्ता समे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु द्यौ शान्ता सादित्येन शान्ता समे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिश शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिर्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजः शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिर्शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः अथ शंवती सूक्तम् शं न इन्द्राग्ने भवतामवोभिः शं न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविताय शम्योः शं न इन्द्रा पूषणा वाजसातो शं नो भगः शमुनः शंसो अस्तु शं न पुरन्दिशमु सन्तु रायः शं न सत्यस्य सुयमस्य शंस शं नो अर्यमा पुरुजातो अस्तु शं नो दाता शमुधर्ता नो अस्तु शं न उरूची भवतु स्वदाभिः शं रोदसी बृहति शं नो अद्रि शं नो देवानां सुहवानि सन्तु शं नो अग्निर्ज्योतिरनीको अस्तु शं नो मित्रावरुणावश्विनाशम् शं न सुकृतां सुकृतानि सन्तु शं न इशिरो अभिवातु वातः शं नो द्यावा पृथिवी पूर्वहूतौ शं मन्तरि